यथा शरीरे प्राणाः भवन्ति, प्राणाः सन्ति चेदेव शरीरं तिष्ठति, प्राणेषु गतेषु शरीरं शीघ्रं नष्टं भवति, तथा संस्कृत शिक्षण शरीरे प्राणभूताः अंशाः के इति पृच्छति चेत् एकः एव सः तादृशः अंशः ध्वनिरूपा संस्कृत भाषा इति भाषारूपेण संस्कृत भाषा संस्कृत शिक्षणे अस्ति चेदेव संस्कृत शिक्षणं शरीरं इव दीर्घकालं तिष्ठेत् शरीर उदाहरणमेव अन्तिम उदाहरणम् इति अत्युत्तम उदाहरणम् इत्यपि अहं न वदामि तथापि मुख्यः विषयः तत्र संस्कृत शिक्षणे ध्वनिमाध्यमेन व्यवहारमाध्यमेन सम्भाषणमाध्यमेन प्रयोगरूपेण संस्कृतभाषा भवेत् लिपिरूपेण न ग्रन्थरूपेण न संस्कृतशिक्षणे प्रधानतया संस्कृतभाषा अध्यापकछात्राणां संवादमाध्यमभाषा भवेत् शिक्षणमाध्यमभाषा भवेत् अपि च छात्राणां मुखेषु शिक्षकाणां मुखेषु सर्वत्र संस्कृतस्य ध्वनेः प्रतिध्वनिः भवेत् इति एतादृशम् अस्माभिः संस्कृतकक्षासु संस्कृतविद्यालये संस्कृतमहाविद्यालये आनेतव्यम् भाषारूपेण संस्कृतभाषा संस्कृतकक्षायां संस्कृतविद्यालये संस्कृतविभागे भविष्यति चेदेव संस्कृतशिक्षणम् अग्रे प्रवर्तेत वर्धेत तदभावे दिने दिने संस्कृत ह्रास अभवेत् यथा इदानीं जायमानम् अस्ति तद् अतः अस्माभिः इदानीं संस्कृत शिक्षणस्य परिवर्तनं करणीयं संस्कृत ध्वनिमाध्यमेन संस्कृत भाषा अस्माभिः अग्रे प्रसारणीया।